वेद सब सत्य विद्याओं का पुस्तक है। वेद सब सत्य विद्याओं का पुस्तक है। वेद का पढ़ना पढ़ाना, वेद का पढ़ना पढ़ाना और सुनना सुनाना, और सुनना सुनाना सब आर्यों का परम धर्म है। परम धर्म है। ओम स्तुता मया वरदा वेद माता प्रचोदयन्तां पावमाने द्विजानाम् आयुः प्राणं प्रजां पशुं कीर्तिं द्रविणं ब्रह्मवर्चसं मह्यं दत्त्वा व्रजत ब्रह्मलोकम्। इदानीं वेदपाठो भविष्यति। अद्य ऋग्वेदस्य प्रथमं मण्डलस्य 54.70 सूक्तस्य पाठो भविष्यति। पाठमान मन्त्रस्य विष्णोर्नुकं वीर्याणि इत्येतानि प्रथमानि पदानि सन्ति। अब वेद पाठ होगा आज ऋग्वेद के प्रथम मंडल के 154वें सूक्त का पाठ किया जाएगा। पाठ किए जाने वाले मंत्र के विष्णोर्नुकं वीर्याणि ये प्रारंभिक पद हैं। इस सूक्त के ऋषि हैं दीर्घतमाह, देवता विष्णु, छंद है 1, 2 का विराट त्रिष्टुप, 3 और 4, 3, 4 और 6 का निचित त्रिष्टुप, 5 का त्रिष्टुप, स्वर है धैवतः। ओम विष्णोर्नुकं वीर्याणि प्रावोचं यः पार्थिवानि विममे रजांसि यो अस्कभायादुत्तरं सधस्थं विचक्रमाणस्त्रेधोरुगायः। ॐ प्रतद्विष्णुस्तवते वीर्येण मृगो न भीमः कुचरो गिरिष्ठाः यस्योरुषु त्रिषु विक्रमणे स्वधिक्षियन्ते भुवनानि विश्वा। ॐ प्रविष्णवेषु समेतु मन्मा गिरिक्षिता उरुगायाय वृष्णे य इदं दीर्घं प्रयतं सधस्थमेको विममे त्रिभिरित्पदिभिः। ॐ यस्य त्रिपूर्णा मधुना पदान्यक्षीयमाणा स्वधया मदन्ति य उ त्रिधातु पृथिवीमुतद्यामेको दाधार भुवनानि विश्वा। ॐ तदस्य प्रियमभिपाथो अस्यां नरो यत्र देवयजो मदन्ति उरुक्रमस्य साहि बन्धुरित्था विष्णोः पदे परमे मध्व उत्सः। ॐ तावां वास्तु तून्युष्मसि गमध्ये यत्र गावो भूरि शृङ्गा अयासः अत्राह तदुरुगायस्य वृष्णः परमं पदमवभाति भूरि। अथ श्रद्धासूक्तम्। ॐ श्रद्धयाग्निः समिध्यते श्रद्धया हूयते हविः श्रद्धां भगस्य मूर्धनि वचसा वेदयामसि। ॐ प्रियं श्रद्धे ददतः प्रियं श्रद्धे दिदासतः प्रियं भोजेषु यज्वस्विदं मा उदितं कृधि। ॐ यथा देवा असुरेषु श्रद्धामुग्रेषु चक्रिरे एवं भोजेषु यज्वस्वस्माकमुदितं कृधि। ॐ श्रद्धां देवा यजमाना वायुगोपा उपासते श्रद्धां हृदयायाकूत्या श्रद्धया विन्दते वसु। ॐ श्रद्धां प्रातरहवामहे श्रद्धां मध्यन्दिनं परि श्रद्धां सूर्यस्य निमृचि श्रद्धे श्रद्धा पयेहनः। इति श्रद्धासूक्तम् इति वेदपाठः।